श्रीगुरुभ्यो नमः। सर्वेषां कृते स्वागतम्। विद्वन्नदीव्रातसहस्रपूर्णं तथा सहस्रप्रभुरत्नपूर्णं वेदादिवाक्यार्थतरङ्गलोलं सभासमुद्रं प्रणमामि मूर्ध्ना। टीम् 3 पक्षतः सर्वेषां कृते स्वागतं व्याहरामि। वाङ्मयभारती परिकल्पनायाम् अद्यतनकथासत्रे अस्माकं भारतीबन्धुत्वेन समागताः सन्ति विद्वांसः नचिकेतवर्याः। सद्यः एव सत्राध्यक्षाः अपि समायान्ति। सत्रस्य आदौ एनयोः परिचयं कारयन्तु इति रवि आचार्यान् प्रार्थयामि। श्री गुरुभ्यो नमः। सर्वेभ्यः मदीयाः नमस्काराः। टीम् 3 द्वारा वाङ्मयभारती इति नूतनः प्रकल्पः परिकल्पितः। वाङ्मयभारती इति काचित् मालिका। अस्यां मालिकायां गते मासे रामायणस्य विषये अस्माभिः उपन्यासः श्रुतः। कथासत्रम् इति प्रस्तुतमालिकायाः नाम। सत्रगोचरः कथासरित्सागरः इति सोमदेवेन रचितः अयं ग्रन्थः अद्य अस्माभिः सर्वैः श्रूयते। अस्य ग्रन्थस्य उपस्थापकाः वर्तन्ते विद्वांसः नचिकेतभट्टाः। एते वेदविज्ञानगुरुकुले एव अद्वैतवेदान्तशास्त्रम् अधीतवन्तः। अध्ययनं परिसमाप्य राष्ट्रीय संस्कृत विश्वविद्यालयः तिरुपतिः तस्मिन् स्थाने सतीशभट्टानामन्तिके विद्यावारिधि पदव्यां शोधनिरताः वर्तन्ते। सम्प्रति केन्द्रीय संस्कृत विश्वविद्यालयस्य शृङ्गगिरिपरिसरे भारतीतीर्थ शास्त्र समुत्कर्ष केन्द्रे सहायक प्राध्यापकत्वेन कार्यं कुर्वाणाः वर्तन्ते। एतान् कार्यक्रमे अस्मिन् अहं स्वागतीकरोमि। स्वागतम्। सत्राध्यक्षाः प्रविशन्ति सद्यः एव। तेषां परिचयम् आदौ किञ्चित् कारयिष्यामि। आचार्याः महाबलेश्वरभट्टाः। एते वेदविज्ञानगुरुकुलस्य प्राचार्याः वर्तन्ते। तथैव वेदविज्ञानशोधसंस्थानस्य निदेशकाः वर्तन्ते। कर्नाटके यानि गुरुकुलानि सन्ति तेषां गुरुकुलानां कर्नाटकगुरुकुलप्रकल्पः इति एकः संयोजनप्रकल्पः वर्तते। तस्य प्रकल्पस्य एते संयोजकाः वर्तन्ते। तथैव महर्षि सान्दीपनी वेदविद्याप्रतिष्ठानस्य सदस्याश्च वर्तन्ते। एतानपि अहं सम्प्रति वचोभिः स्वागतीकरणं करोमि। यदा प्रविशन्ति तत ऊर्ध्वमपि स्वागतीकरणं करिष्यामः। आगतेभ्यः सर्वेभ्यः अपि मत्पक्षतः अस्माकं टीम् 3 पक्षतश्च स्वागतवचांसि उक्त्वा कार्यक्रमम् अग्रे सरतु इति निवेदयामि। श्री गुरुभ्यो नमः। मम ध्वनिः श्रूयते किल? श्रूयते आचार्यः। वन्दे गुरुं शिवं साम्बं दक्षिणामूर्तिमव्ययं यद्वन्दनेन मन्दोऽपि विन्देत् गुरुसमानताम्। सत्रेऽस्मिन् उपस्थितेभ्यः समेभ्योऽपि विद्वद्भ्यः मदीयाः हृत्पूर्वकाः प्रणामाः। अस्मिन् सत्रे कथासत्रे भारतीबन्धुत्वेन समाहूतः। वस्तुतः अहं भारतीबन्धुः बान्धव्यम् एतावता सरस्वत्या सह न सम्प्राप्तम्। अहं तु सेवकः, बन्धुकामः, भारतीबन्धुः बुभूषुः अहं। तथापि मां ये अत्र भारतीबन्धुत्वेन आहूतवन्तः तेभ्यः पुनः कार्तज्ञ्यं विनिवेद्य मदीयं किञ्चित् वक्तव्यं यथामति यथा कालञ्च निरूपयामि। कथासरित्सागरः इति अयं ग्रन्थः अद्य विषयत्वेन स्वीकृतः। सोमदेव भट्टः
काश्मीरदेशीयः सोमदेवभट्टः अस्य ग्रन्थस्य कर्ता। का अस्य ग्रन्थस्य पृष्ठभूमिका इति कतिभिश्चित् वाक्यैः उक्त्वा विषयं कथां प्रविशामि। अनन्तनामकस्य राज्ञः दशमशताब्दौ अनन्तनामकः राजा आसीत्। तस्याः सूर्यमती नाम्नी राज्ञी पत्युः स्वर्गवासीय शोकवशात् सा दुःखिता आसीत्। तदानीं तदास्थानस्य पंडितः सोमदेवः रमणीयां कथां संकलयति। वस्तुतः अयं ग्रन्थः न स्वीयः। अयं ग्रन्थस्तु गुणाढ्येन कृतः। गुणाढ्यः सातवाहन अथवा शालिवाहन प्रथमशताब्दी, इदानीम् अस्माभिः शकरूपेण उच्यमानः यः राजा शालिवाहनः, तत्काले यः गुणाढ्यः इति महान् कविः आसीत्, तत्कविना कृतः ग्रन्थः बृहत्कथा रूपः। तस्याः बृहत्कथायाः एव संक्षिप्तस्वरूपम् इदम्। कथा साहित्यं नाम किम् इत्युक्ते काव्यसाहित्यस्य प्रधानमङ्गं। काव्यसाहित्यं यदा महाकाव्यादिकं पठामः अत्यन्तक्लिष्टभाषाः, समस्तपदानि एवं तत्रत्य अलङ्कारशास्त्रादि कारणतः सारल्येन सर्वेषां काव्यशास्त्रे अथवा काव्यसाहित्ये रुचिः न उत्पद्यते। नाटकमपि यदा प्रेक्षकाः पश्यन्ति तदानीमेव रसम् अनुभवितुं शक्नुवन्ति, परन्तु ताभ्यां विलक्षणा भवति इयं कथा। कथा तु आविद्वत् पामरं सर्वेषां रसं जनयत्येव, संतोषं जनयत्येव। सरिद्रूपाणां कथानां सागरः इव अयं ग्रन्थः। का पृष्ठभूमिका इति अहं गुणाढ्यः कथं बृहत् कथां रचयति तद्विषये स्वयं अस्मिन् ग्रन्थे कथासरित्सागरे सोमदेवाचार्यः एव ब्रवीति। शिवः पार्वती कैलासे स्तः। पार्वती शिवं पृच्छति, एकां नूतनां कथां वदतु, या कथा एतावता केनापि न श्रुता स्यादिति। तत् श्रुत्वा शिवः काञ्चित् एवमेव एकां कथां श्रावयति। ततः पार्वती कुपिता भूत्वा सम्यक् कथां वद इति किञ्चित् तर्जयति। तदानीं शिवः सप्त विद्याधराणां, विद्याधराः इति किं देवयोनि विशेषाः भवन्ति, यथा यक्ष किन्नरादयः भवन्ति, गणाः इति उच्यन्ते, कुबेरगणः तद्गणः इति, तद्वद् विद्याधराः, तेषां सप्त विद्याधराणाम् एकाम् अपूर्वां कथां शिवः वदति। तत् कथा निरूपणकाले पार्वत्या नन्दी आज्ञिप्तः, इतः परम् अस्मिन् द्वारे कोऽपि न प्रविशेत्, अत्र न प्रविशेत्। तदानीं पुष्पदन्तः इति एकः विद्याधरः, यक्षः वा गणः, शिवस्य गणः किङ्करः तत्र प्रविशति। नन्दी तं रुणद्धि, न गच्छ इति। तथापि पुष्पदन्तः स्वयोगप्रभावेण अन्तः प्रविश्य सर्वां कथां शृणोति। पुष्पदन्तः सकलां कथां श्रुत्वा स्वपत्नीं जया नाम्नीं पत्नीं सम्पूर्णां कथां श्रावयति। इयं या पत्नी सा गत्वा पार्वत्याः निकटे सम्पूर्णां कथां वदति, इयम् अद्भुता कथा भवत्या श्रुता किम् इति।
तदानीं पार्वती अत्यन्तं खिन्ना शिवस्य निकटं गत्वा कलहमिव करोति। भवता यदुक्तम् अहम् अपूर्वां कथां श्रावयामि, इयं कथा तु पुष्पदन्तस्य पत्नी जानाति, कथं त्वया अपूर्वा कथा श्राविता। तदानीं शिवः मया तु अपूर्वा कथा एव श्राविता। शिवः समाधिस्थितिं गत्वा योगदृष्ट्या पश्यति किं संवृत्तमिति। तदा ज्ञायते पुष्पदन्तः योगप्रभावेण सकलां कथां श्रुतवान् इति। इदं ज्ञात्वा पार्वती अत्यन्तं खिन्ना पुष्पदन्तं शपति, मनुष्यजन्मरूपेण भूमौ अवतरतु, एवं रूपेण शपति। तत् शापं श्रुत्वा तन्मित्रं माल्यवान् इति एकः गणः, सोऽपि शिवस्य किङ्करः, सः पार्वत्योः पादयोः पतित्वा पृच्छति, शापस्य निवारण उपायं पृच्छति। तदानीं पार्वती समाहिता सती वदति, तत्र किं भवानपि पुष्पदन्तेन सह मनुष्यजन्मरूपेण भूमौ अवतरतु, उभयोः अवतरणं भवति। यः पुष्पदन्तः सः वररुचिः इति रूपेण जन्म प्राप्नोति कौशाम्बी नगरे, गुणाढ्यः इति नाम्ना माल्यवान् जन्म प्राप्नोति प्रतिष्ठानपुरे। एवं रूपेण जन्म प्राप्य उभयोः जन्म भवति। तदानीं शापस्य निवारण उपायः, यद्यपि अयम् उपायः न अन्यैः ज्ञातः, तदानीं तैः विस्मृतः, जनिप्राप्तैः विस्मृतः, परन्तु शिवः कथयति पार्वतीम्, अयम् उपायः वर्तते, कदा एवं भविष्यति इति। तत्र कश्चित् कुबेरस्य सेवकः, सः स्थिरशिराः इति नामकः यः राक्षसः, तेन सह मैत्रीं कृतवान्। मैत्रीं कृत्वा कुबेरस्य कोपभाग् जातः। कुबेरेण सह शप्तः, भवान् तत्र गच्छ, पृथिवीं गच्छ इति। तदानीं तन् भ्रात्रा दीर्घजङ्घः इति तस्य नाम, दीर्घजङ्घेन कुबेरः प्रार्थितः। कुबेरेण शापस्य उपायः उक्तः, पुष्पदन्तः इति एकः भूमौ अवतरति, तस्य मित्रं गुणाढ्यः इति। यदा पुष्पदन्तः आगत्य, यदा पुष्पदन्तं भवान्, पुष्पदन्तः यदा आगच्छति तदानीं भवान् तं स्मारयतु, भवान् वररुचिः न अपि तु पुष्पदन्तः इति। तदानीं वररुचिः सम्पूर्णं स्वजातिवृत्तान्तं स्मरति, पूर्वजन्मवृत्तान्तं स्मरति, स्मृत्वा च याः कथाः शिवेन श्राविताः ताः कथाः भवते कथयति। ताः कथाः भवान् गुणाढ्याय इत्युक्ते माल्यवान् यः, तस्मै कथयतु। तदानीम् उभयोः अपि शापः नष्टः भविष्यति, शाकात् विमुक्तौ उभौ अपि भवतः इति एवं रूपेण निरूपयति। पुष्पदन्तः आगत्य इमां कथां काणभूति, अयं यः यक्षस्य किं कुबेरस्य सेवकः, सः काणभूति नाम्ना राक्षसः भूत्वा विन्ध्याचले प्रायः तद् वने जन्म प्राप्नोति। तदानीं पुष्पदन्तः तत्र प्राप्य काणभूतिं श्रावयति सकलाः कथाः। तत् श्रुत्वा यदा गुणाढ्यः, कदाचित् कालान्तरे गुणाढ्यः यदा तद्वनम् आगच्छति, तदानीं गुणाढ्यः अपि ताः कथाः शृणोति। किं जातं, गुणाढ्यः प्रतिष्ठानपुरे जन्म प्राप्तवान्। तदानीं सः सातवाहनः इति, सातवाहनस्य राज्ञः आस्थाने मन्त्रीरूपेण कार्यं करोति स्म। केनचित् कारणेन राज्ञा सह कलहः अथवा स्ववैमनस्य कारणतः सः संस्कृतभाषामेव परित्यक्तवान्। इतः परं संस्कृतभाषणमहं न करिष्यामि इति। ततश्च वनं ययौ।
तदानीम् अयं काणभूतिः पिशाचः पैशाच भाषया, पैशाची भाषा इति वदन्ति, अत्र बहुत्र पैशाची भाषा इति उल्लेखः आगच्छति। बहवः किं वदन्ति नाम पश्चिम उत्तर पश्चिम प्रदेशीया इयं भाषा, केचन प्राकृतभाषा एव पैशाची भाषा अथवा पैशाची इति भाषैव नास्ति इति बहूनि मतानि सन्ति। परन्तु प्राकृततुल्या भाषा इति तु अस्ति, संस्कृतात् विलक्षणा या इदानीं नोपलभ्येत सा भाषा गुणाढ्ये, तया भाषया गुणाढ्यः शृणोति, सकलाः कथाः शृणोति। तदानीं सर्वाः कथाः श्रुताः इति कृत्वा तत्र वने कुत्रचित् मष्यादिकं न प्राप्यते इति कृत्वा स्वरक्तेन पत्रेषु 7 लक्षपरिमिताः श्लोकाः, श्लोकनिबद्धाः कथाः कुत्रचित् पत्रेषु निबद्धाः, तानि पत्राणि राज्ञे सातवाहनाय प्रेषयति। सः सातवाहनः तत्र आदरम् अपश्यन् कथाः न शृणोति, न पश्यति। तेन खिन्नः ताः कथाः उच्चारयन् एकैकं पत्रम् अग्नौ स्थापयति। तदानीं तावता 6 लक्षपरिमितश्लोकाः दग्धाः, श्लोकपत्राणि दग्धानि। 1 लक्षपरिमिताः परिमितश्लोकाः रक्षिताः। तदानीं तत्रत्य वने ये पक्षिणः आसन् ते पक्षिणः पशवश्च कथाः श्रुत्वा अन्यद्रसम् अनुपलभमानाः अत्यन्तं क्षीणाः, तेषां मांसम् अत्यन्तं न्यूनं जातं, तेन रोगः आगतः। तादृश मांसं सातवाहनः भक्षयति। सातवाहनः तद् भक्षयित्वा रोगग्रस्तः भवति। तदानीं कः उपायः इति पृष्टे तत् 1 लक्षपरिमितं प्रायेण अवशिष्टं तत् पत्रं संरक्षतु इति आदेशः भवति। तदानीं गुणाढ्येन लिखितं 1 लक्षपरिमितश्लोक 1 लक्षपरिमितश्लोकसङ्ग्रहं सातवाहनः संरक्षति। तेन च शापात् विमुक्तः, रोगात् विमुक्तः भवति। इदम् एव 1 लक्षपरिमितश्लोकसङ्ग्रहरूपः ग्रन्थः बृहत्कथा इति। बृहत्कथा एते काश्मीरदेशीयाः सर्वेपि शैवाः, अतः शिवं परमं मन्यमानाः। एताः कथाः न अस्माभिः कृताः, शिवेनैव कृताः इति वक्तुं कथं जातं नाम काणभूतिः गुणाढ्यं श्रावयति कथाः, गुणाढ्यः लिखति। तर्हि इयं कथा गुणाढ्येन लिखिता इति वदुच्यते। वस्तुतः गुणाढ्योऽपि न लेखकः इति ग्रन्थकर्तुः आशयः। गुणाढ्यः तु काणभूतेः सकाशात् शृणोति। काणभूतिः कथं श्रुतवान् नाम पुष्पदन्तात् श्रुतवान्। पुष्पदन्तः कथं श्रुतवान् नाम शिवात् श्रुतवान्। तर्हि शिवः एव अस्य ग्रन्थस्य कर्ता इति ग्रन्थकर्तुः अयम् अभिप्रायः वर्तते। अतः शिवेन उक्ता इयं कथा पुराणतुल्याः कथाः इति आशयः अस्ति। तर्हि एवं रूपेण गुणाढ्येन कृताः कथाः, एते श्लोकाः अपि मया पूर्वं यथा उक्तं तस्य संस्कृतभाषायां द्वेषः सञ्जातः। अतः संस्कृतं न भाषते, न शृणोति, न लिखति। अतः पैशाचभाषया एव इमं ग्रन्थं, बृहत्कथारूपं ग्रन्थं प्रणीतवान्। अद्यत्वे सः ग्रन्थः नोपलभ्यते। 1 लक्षपरिमितः सः ग्रन्थः नोपलभ्यते। तां कथामेव, सा कथा बहु प्रसिद्धा तत्काले काश्मीरप्रदेशादिषु। तदानीम् अनन्तराज्ञः स्वपुत्रेण कलशनामकेन कलहः जातः। तत् कलहकारणेन सूर्यमती अनन्तराज्ञः पत्नी अत्यन्तं खिन्ना, अत्यन्तं तस्याः मनः अत्यन्तं खिन्नम् इति कृत्वा तत् विनोदाय कथाः रचयति संस्कृतभाषया अयं सोमदेवः। तत्र एवं रूपेण श्लोकाः श्रूयन्ते। यथा मूलं तथैवेतत् न मनागप्यतिक्रमः। यथा मूलं नाम यथा बृहत् कथा वर्तते तथैव मया एताः कथाः प्रणीयन्ते।
ग्रन्थविस्तारसङ्क्षेपमात्रं भाषा च भिद्यते। तर्हि को भेदः? ग्रन्थविस्तारसङ्क्षेपमात्रं भाषा च। सः ग्रन्थः पैशाच भाषया लिखितः, सः ग्रन्थः 1,00,000 अयं ग्रन्थस्तु 20,000 श्लोकपरिमितः। अस्मिन् ग्रन्थे अहं ग्रन्थस्य यदा निरूपणं करोमि तदानीं वदामि कति श्लोकाः, कति लम्बकानि इत्यादि। भाषामात्रञ्च भिद्यते। औचित्य अन्वय रक्षा च यथाशक्ति विधीयते। यथावत् ग्रन्थस्य निरूपणं तथैव मया क्रियते। कथासाराभिघातेन काव्यांशस्य च योजना, नाम रस अत्यन्तं समीचीनां रीतिम् उपयुज्य मया काव्यस्य योजना क्रियते। वैदग्ध ख्याति लोभाय मम नैवायम् उद्यमः। तदर्थं ख्यात्यादि कृते अहं ग्रन्थं न करोमि, किन्तु नाना कथाजाल स्मृति सौकर्य सिद्धये। तर्हि नाना कथाः तेषां संग्रहं कर्तुम् एव मया एतावान् प्रयत्नः क्रियते। अयं गुणाढ्यः यथा महाभारतस्य प्रणेता व्यासः, यथा वा व्यासमहर्षिः, यथा वा रामायणस्य प्रणेता वाल्मीकि महर्षिः, तथैव दृश्यते बृहत्कथायाः प्रणेता गुणाढ्यः। गोवर्धनाचार्यः इति आर्यासप्तशतीकारः। आर्यासप्तशती इति 700 श्लोकाः आर्यावृत्ते निबद्धाः। तस्मिन् कथयति, श्रीरामायण भारत बृहत्कथानां कवीन् नमस्कुर्मः। तिस्रोता इव सरसा सरस्वती स्फुरति यैर्भिन्ना। नाम सरस्वत्याः स्रोतस्त्रयं निरूपितम्। एकं महाभारतं, रामायणं, बृहत्कथा इति। तत्र अस्माभिः रामायणस्य उपजीव्यता अनन्तरं महाभारतस्य उपजीव्यता सम्यक् ज्ञायते। नाम तद् उपजीव्य बहवः ग्रन्थाः प्रणीताः। रामायणं उपजीव्य चम्पूरामायणम् अन्यत्, महाभारतम् आदाय अन्यत्, भारतचम्पू इत्यादि बहवः ग्रन्थाः अस्माभिः ज्ञायन्ते। बृहत्कथाम् उपजीव्यापि बहवः ग्रन्थाः प्रणीताः वर्तन्ते। तेषां नामानि अहं पठामि। सर्वे प्रसिद्धाः ग्रन्थाः। मुद्राराक्षसम्, अत्र चाणक्यकथा अत्र आगच्छति। नन्दः, चाणक्यः इत्यादि कथाः अत्र आगच्छन्ति। मुद्राराक्षसम्, मृगावती, नागानन्दं, रत्नावली, प्रियदर्शिका, कादम्बरी, मालतीमाधवः, पञ्चतन्त्रं, हितोपदेशः। अस्माभिः कथा इत्युक्ते किं ज्ञायते? पञ्चतन्त्रकथा, हितोपदेशः इति यौ ग्रन्थौ अस्माभिः ज्ञायते। तयोः ग्रन्थयोः अपि उपजीव्य काव्यम् इदमेव भवति, बृहत्कथा इत्येव भवति। बृहत्कथाकारस्य विषये गोवर्धनाचार्यः पुनः इदं वदति, अयं स्वयं व्यासः इति। किं जातं? व्यासः बहुकालं जीवनं करोति, तेन तस्य यशः न्यूनं भवति। अतः व्यासेन पुनः अवतरणं कर्तव्यमिति एवं रूपेण अवतरितवान् इति। श्लोकः एवमस्ति, अतिदीर्घजीविदोषात् व्यासस्य यशोपहृतं हन्त। केनोच्यते गुणाढ्यः स एव जन्मान्तरापन्नः इति। अवश्यं स एव जन्मान्तरापन्नः। गुणाढ्यः व्यासः एव। यतोहि 1,00,000 परिमित, नाम 7,00,000 परिमित कथाः न साधारणेन मनुष्येन कर्तुं शक्याः इति। एवं रूपेण गुणाढस्य किं बृहत्कथायाः अथवा कथासरित्सागरस्य का पृष्ठभूमिका इति मया उक्तम्। इतः परं विषयं प्रविशामि। सामान्यतः कथा अपि उक्ता, सा कथा एव अग्रे सरति। तत्र प्रथम मंगलश्लोकं, कथासरित्सागरस्य मंगलश्लोकं पठामि। अत्यन्त रमणीय शैली ग्रन्थकारस्य वर्तते। श्रियं दिशतु वशम्भोः श्यामः कंठो मनो भुवा अंकस्थ पार्वती दृष्टिपाशैरिव विवेष्टितः। मनसि भवति इति मनोभूः, तेन मनोभुवा। मनसि भवति कामः, कामदेवः इत्यर्थः। मनोभुवा इत्यनेन कामेन। अत्र शिवस्य कंठः प्रार्थ्यते। श्रियं दिशतु वशम्भोः श्यामः कंठः। शिवस्य यः श्यामः कंठः सः श्रियं
माङ्गल्यं प्रयच्छतु दिशतु। सः कण्ठः कीदृशः वर्तते इत्युक्ते कामदेवः स्वयमेव कामदेवः सर्वत्र स्वबाणप्रहारं करोति इति प्रसिद्धम्, परन्तु स्वयं बाणप्रहारं न करोति शिवस्य उपरि, यतोहि एकवारं कृतवान् तेन भस्मीजातः। अतः इतः परं तु कामदेवः स्वयं प्रहारं न करोति, प्रहारं कारयति। कथं मनोभुवा अंकस्थ पार्वती दृष्टिपाशैः शिवस्य अंके विद्यमाना या पार्वती तस्याः दृष्टिरेव पाशः, तस्याः दृष्टिरेव बाणः इति। तैः विवेष्टितः यः कण्ठः वर्तते सः पातु इति प्रथमं शिवं नमस्करोति, शिवकण्ठं नमस्करोति। अनन्तरं गणेशं नमस्करोति, गणेशं न नमस्करोति, गणेशशुण्डां नमस्करोति। ग्रन्थकारस्य एवं शैली अस्ति, साक्षात् तद्देवः न नमस्क्रियते इति। सन्ध्या नृत्तोत्सवे ताराः करेण उद्धूय विघ्नजित् शीत्कार सीकरैरन्याः कल्पयन्निव पातु वः। का स्थितिः कल्पिता, कवेः सामर्थ्यम् अत्र पश्यन्तु भवन्तः। सन्ध्याकाले बहवः गजाः नृत्यं कुर्वन्ति कुत्रचित् जलाशय निकटे, शुण्डां स्वीकृत्य जलम् उपरि क्षिपन्ति। तर्हि तत् कथं दृश्यते, सन्ध्याकाले तारकादिकं नभसि द्रष्टुं शक्यते, परन्तु यदा शुण्डद्वारा तज्जलं नभसि क्षिपन्ति गजाः तदानीम् इतोपि अधिकाः ताराः कल्पिताः इव दृश्यन्ते। तर्हि तादृशं तद्दृश्यं तत्र तादृशशुण्डा यस्य वर्तते विघ्नजित् सः अस्मान् पातु। एवं रूपेण अत्र अन्वयः। सन्ध्या नृत्तोत्सवे अन्वयः एवं भवति, सन्ध्या नृत्तोत्सवे करेण उद्धूय शीत्कार सीकरैः अन्याः ताराः कल्पयन् इव पातु विघ्नजित्। ईदृशः विघ्नजित् अस्मान् पातु इति एवं रूपेण नमस्करोति। अनन्तरं पार्वतीं सरस्वतीं नमस्करोति। श्लोकः एवं प्रणम्य वाचं निःशेष पदार्थोद्योत दीपिकां। पदार्थ सर्वपदार्थ उद्योत दीपिका रूपा इयं सरस्वती नमस्क्रियते। एवं रूपेण देवताः नमस्कृत्य ग्रन्थस्य आरम्भं करोति। तत्र प्रधानाः कथाः अद्य वक्तव्यत्वेन याः स्वीकृताः ताः कथाः इत्थं सन्ति। शिवपार्वतीसंवादः, पुष्पदन्तशापः, काणभूतिकथा, यद्यपि अत्र बह्व्यः कथाः मया संक्षेपेण उक्ताः, वररुचिकथा, व्याडिकथा, वर्षकथा, पाणिनीकथा, गुणाढ्यकथा, सातवाहनकथा। यथा समयं संक्षेपेण वा अहम् एताः कथाः वदामि। शिवपार्वतीसंवादः अत्यन्तम् अयं रमणीयः भागः इति कृत्वा कुत्रचिदहं श्लोकानपि पठामि। तत्र पार्वती पृच्छति शिवं, रम्यां काञ्चित् कथां ब्रूहि देवाद्य मम नूतनां। काचित् कथां कथयतु, यथा उक्तं रम्यां काञ्चित् कथां ब्रूहि देवाद्य मम नूतनाम्। तदानीं शिवः पार्वतीं पीडयति इव, भूतं भवद्भविष्यद्वा किं तत् स्यात् जगति प्रिये, भवती यन्न जानीयात् इति शर्वोऽप्युवाचताम्। तादृशं किं वर्तते यत् भूतं भविष्यत् वर्तमानं भवती न जानाति, तर्हि अहं कथं वा नूतनां भवत्या अज्ञातां कथाम् अहं कथयिष्यामि इति बहु आग्रहं करोति इति कृत्वा शिवः एकां कथां वदति। का कथा इत्युक्ते, पुरा एकं बृहत् शिवलिङ्गमिव आसीत्। तदानीं द्वौ पुरुषौ तत्र प्रेषितौ, एतस्य अन्तं ज्ञात्वा आगच्छन्तु इति।
एकः उपरि गच्छति, एकस्तु अधः गच्छति। उपरि गच्छति प्रायः उपरि गत्वा सः एकत्र अन्तः आगतः इति असत्यं मृषा उक्त्वा शिवं किं तं येन अग्नित्तौ इमौ तं कथयति मम पुत्रो भव। अतः शिवः एव वदति अहं प्रसन्नः, भवान् एतस्य अन्तं ज्ञातवान्, वदतु कः वरः तव इति। तदानीं सः वदति मम पुत्रः भव इति। तत् कारणतः सः अत्यन्तम् अपूज्यः भविष्यति, सः ब्रह्मा। अनन्तरं विष्णुः अन्तं न जानाति, मया अन्तः न ज्ञातः, अहं तु भवतां सेवकः भवितुम् इच्छामि इति यदा वदति तदानीं सः विष्णुः प्रसिद्धः, तस्य मन्दिराणि दृश्यन्ते अस्माभिः इति एकां कथां वदति। इयं प्रसिद्धा कथा इति कृत्वा एवं रूपेण कथा उच्यते। वस्तुतः शिवः पार्वत्याः पीडनमिव कर्तुम् इच्छति, अहं कथां न वदिष्यामि इति। तदानीं पार्वती अत्यन्तं कुपिता भूत्वा धूर्तस्त्वं, कथं वदति नाम पार्वती, धूर्तस्त्वं न कथां हृद्यां कथयति अर्थितोऽपि सन्। भवान् धूर्तः, मया हृद्या कथा पृष्टा, तां तु नैव कथयति। इदं पुराणकथा वा किमपि अन्यां कथां वा भवान् श्रावयति, या कथा सर्वैः ज्ञायते। इयं प्रसिद्धा कथा, इयं कथा सर्वैः प्रायेण ज्ञायते इति कृत्वा एकां नूतनां कथां वद इति उक्तं। तदानीं नूतनां कथाम् आरभते। सप्तविद्याधराणां कथाः श्राव्यन्ते। तदानीं कैरपि नागन्तव्यमिति, परन्तु सा पुष्पदन्तः शृणोति, तत् कथा तु मया उक्ता एव, तत् पत्नी जया जानाति। तदानीम् अत्र लिखन्ति श्रुत्वाथ गत्वा भार्यायै जायायै सोऽप्यवर्णयत् को हि वित्तं रहस्यं वा स्त्रीषु शक्नोति गूहितुम्। तादृशं किं वित्तं वा रहस्यं वा अस्ति यत् गूहितुं गोपयितुं शक्यते स्त्रीषु इति एवं रूपेण अयं कविः कथयति। अनन्तरं जगौ जाया प्रतिहारी स्त्रीषु वाक् संयमः कुतः। जया अपि बहुत्र कथितवती, अतः रहस्यं ज्ञातं चेत् कुत्र संयमः इति न ज्ञायेत इति कृत्वा तेन कारणेन पुष्पदन्तः शापं प्राप्नोति। शापस्य उपायः कः इति पुष्पदन्तकथाम् अहं वदामि इदानीं। द्वितीया कथा, तर्हि पुष्पदन्तस्य शापः जातः। शापे प्राप्ते माल्यवान् तं रक्षति, एवं रूपेण शापः मम गच्छतु इति। तदानीम् अग्रे कथा शापः कथं गच्छति इति काणभूतिकथा अपि मया सा उक्ता एव, अतः सा न उच्यते। इतः परं काणभूति इदं सर्वं वदति। किं वदति नाम, एवं रूपेण कुबेरः मम कृते शापं दत्तवान्, अहम् एवं रूपेण जातः, मम शापस्य उपायः भवान् ताः कथाः कथयति चेत् मम शापः मुक्तः, अहं शापात् विमुक्तः भवामि इति वदति। तदानीं वररुचिः स्ववृत्तान्तं श्रावयति आदौ। अस्तु, सम्पूर्णाः कथाः श्रावयति। भवान् सामान्यः न, भवान् तु विलक्षणः वर्तते, कः भवान् इति स्ववृत्तान्तं कृपया श्रावयतु इति। तत् अस्ति ग्रन्थलक्षाणि सप्त महाकथाः कात्यायनेन कथिताः काणभूतिस्ततो ब्रवीत्। अत्र ग्रन्थे नामत्रयं दृश्यते। एकस्तु कात्यायनः, वररुचिः, एकश्रुतधरः इति। श्रुतधरः इति वा, एते त्रयः अपि पुष्पदन्तस्य इमानि नामानि पुष्पदन्तस्यैव नामानि भवन्ति। अतः कदाचित् कात्यायनः, कदाचित् वररुचिः, कदाचित् एकश्रुतधरः इति नाम्नः प्रयोगः अस्ति। तदानीं देवरुद्रावतारस्त्वं कोऽन्यो वेत्ति कथामिमां त्वत्प्रसादात् गतप्रायः सशापो मे शरीरतः। भवान् देवः, भवान् स्ववृत्तान्तं श्रावयतु इति। तदानीं सः स्ववृत्तान्तं श्रावयति। कौशाम्बी नगरे अग्निशिखः सोमदत्तः नाम, सोमदत्त आख्यः एकः ब्राह्मणः, तस्य पत्नी वसुदत्ता इति। इयं वसुदत्ता मुनिकन्या पूर्वम् आसीत्। केनचित् शापे दत्ते सा भुवम् अवतीर्णा
वसुदत्ता नाम्ना। ततः परं बाल्ये एव मम इत्युक्ते वररुचेः पितुः मरणं जातम्। अत्यन्तं कष्टेन मां मम माता पालितवती। कदाचित् मद्गृहं प्रति द्वौ ब्राह्मणौ एकरात्रि निवासार्थं गृहम् आगतौ। तदानीं बहिः किञ्चित् गानं श्रुत्वा नन्दः इति सोमदत्तस्य मित्रं, सः नटः, सः गानेन सह नृत्यं करोति स्म। तद् नृत्यं स्मृत्वा भवतः पितापि एवं किं करोति स्म इति अत्यन्तं रोदनं करोति सा वसुदत्ता। तदानीं बालः वदति, वररुचिः वदति, कात्यायनः वदति, मातः मा रोदीः, अहं दृष्ट्वा सर्वम् अहं किं ज्ञात्वा अहं भवत्याः निकटे, भवत्याः पुरस्तात् तथैव नृत्यं करिष्यामि, तथैव गीतं गायामि इति वदति। तत् श्रुत्वा द्वौ ब्राह्मणौ विस्मयम् आपन्नौ। अनन्तरं तथैव नृत्यं करिष्यति अयं, तद् दृष्ट्वा ब्राह्मणाः, नाम एकस्य नाम व्याडिः इति, अपरस्य नाम इन्द्रदत्तः इति। तर्हि व्याडिः स्ववृत्तान्तं, स्वकथां श्रावयति। इयं वररुचिकथा एव, तन्मध्ये एव व्याडिकथा आगच्छति। वस्तुतः कथाद्वयं प्रधानमत्र, वररुचिकथा, गुणाढ्यकथा। तन्मध्ये एव कथाः मध्ये उपकथाः एवं रूपेण आगच्छति। तदानीं व्याडि कथयति, मम श्लोकः एकः अस्ति, वेतसाख्ये पुरे, वेतस आख्ये पुरे मम माता मम पुत्रं किं मम भ्रातरञ्च इन्द्रदत्तञ्च पालयति। वस्तुतः ममापि पिता शीघ्रमेव बाल्ये एव दिवङ्गतः, अतः माता पालयति। तदानीं केनचित् उक्तं, वर्षः इति एकः आचार्यः वर्तते, तस्य निकट, सः अत्यन्तं विद्वान् वर्तते, तस्य निकटं गत्वा अध्ययनं क्रियताम्। तदानीम् उभौ अपि अध्ययनकामौ तत्र गत्वा अध्ययनार्थं प्रार्थनं कर्तुं तद् ग्रामं गच्छतः, वर्षस्य निकटं गच्छतः। परन्तु तदानीं ग्रामे एका स्त्री कथयति, अयं वर्षः तु न बुद्धिमान् वर्तते, अयम् अत्यन्तं जडः मूर्खः वर्तते, गत्वा तस्य गृहं पश्यतु, केवलं ब्राह्मणबन्धुः इति वत्, किं ब्रह्मबन्धुरेव अस्ति अयम्, अयं तु न पाठयितुं शक्नोति इति वदति। तदानीं सः तत् ज्ञातुं सः उभौ अपि, व्याडि इन्द्रदत्तौ अपि वर्षस्य निकटं गच्छतः। तद् गृहं दृष्ट्वा, वस्तुतः तथैव तद् गृहम् आसीत् इति कृत्वा खिन्नौ भवतः, तदानीं तत् पत्नी, वर्षस्य पत्नी पृच्छति, सुलक्षणौ भवन्तौ केन प्रयोजनेन अत्र समागतौ इति। तदानीं वर्षस्य निकटे अध्ययनं कर्तुं वयम् आगताः, परन्तु वर्षः न एवं रूपेण जातः इति अस्माभिः न विदितम् इति एवं सर्वं वदति। तदानीं सा स्त्री एव सम्पूर्णां कथां श्रावयति, कुतः वर्षः एवं जातः इति। ब्राह्मणस्य निन्दनं कस्यचित् ब्राह्मणस्य निन्दनं तेन कृतं, तत्कारणेन वर्षस्य शापः जातः। तदानीं वर्षः कार्तिकेयम् उपासते शापविमोचनार्थं। कार्तिकेयः वरं प्रयच्छति, यदा एकश्रुतधरः कश्चित् बालकः भवद् निकटे अध्ययनार्थं यदा आगच्छति, तदानीं भवान् सकलं शास्त्रं स्मरिष्यति इति। वस्तुतः वर्षः उपवर्षः इति उभौ भ्रातरौ, कथायां मया एवं वक्तव्यम्, उभौ भ्रातरौ, एकः अत्यन्तम् उपवर्षः अत्यन्तं विद्वान् बुद्धिमान् धनिकः, वर्षस्तु न धनिकः। एवं रूपेण यदा, परन्तु कार्तिकेयस्य वरं प्राप्य एतौ तं पुत्रं द्रष्टुं, नाम एकश्रुतधरः पुत्र वर्तते इति, तदानीम् आकाशे वाणी काचित् जायते। एकश्रुतधरः इति एकः पुत्रः जनिम् अलभत, तम् अन्विषन्तु
यदा सः प्राप्यते तदानीम् अवश्यं वर्षः पाठयिष्यति इति। तदानीम् अन्वेषणं कुर्वन्तौ कुर्वन्तौ वयम् आगतौ भवानेव एकश्रुतधरः इति अस्माभिः न विदितमासीत्। एवमुक्त्वा तां कथां श्रावयन्ति। तदानीम् इन्द्रदत्त, व्याडी, अनन्तरं कात्यायनः, वररुचिः, एकश्रुतधरः त्रयः अपि वर्षस्य निकटं गच्छन्ति। वर्षस्य निकटं गत्वा तन्निकटे अध्ययनं कुर्वन्ति। अध्ययने कृते कात्यायनस्तु एकवारं श्रुत्वा तत्सर्वं गृह्णाति। द्विः श्रुतं व्याडी गृह्णाति, त्रिः श्रुतं इन्द्रदत्तः गृह्णाति। एवं रूपेण पाठनं दृष्ट्वा नन्दः इति तत्रत्य राजा वर्षस्य निकटे वर्षाय प्रभूतं धनं प्रयच्छति। ततः परं वर्षस्य समीपे बहवः छात्राः आगच्छन्ति, समीचीनं तस्य गुरुकुलं चलति। ततः परं तर्हि इयं व्याडी कथा तु सम्पन्ना। व्याडी कथम् एवं रूपेण वर्षस्य निकटं गच्छति इति। इतः परं पाणिनि कथा, तन्मध्ये उपकथाः सन्ति। तत्र उपकोशा इति, उपवर्षस्य एका पुत्री उपकोशा नामिका, तस्याः विवाहः कात्यायनेन सह भवति, प्रणयः भवति इत्यादि कथाः सन्ति। ताः कथाः त्यक्त्वा अहम् अग्रिमां कथां गच्छामि। पाणिनिः इति, यदा वर्षः अत्यन्तं प्रसिद्धः, अत्रैव पठनं कर्तव्यम् इत्यादि रूपेण तादृशं तत् स्थानं सञ्जातं, तदानीं तत्र श्लोके एवमेव अस्ति, जडमतिः जडबुद्धिः पाणिनिः वर्षस्य निकटम् अध्ययनार्थम् आगतः। बहु पठितं चेदपि सम्यक् न गृहीतम्। अतः वर्षस्य पत्नी पाणिनिं तर्जयति, किम् अत्र आगतं, तपः करोतु, शिवं प्रार्थयतु। तदानीं शिवेन सह, इदं सर्वं वररुचिः पुनः कथयति, शिवेन सह शिवस्य प्रसादात् एकं विलक्षणं व्याकरणं पाणिनिः प्राप्नोति, नवं व्याकरणं प्राप्नोति। तदानीम् अन्यवैयाकरणाः ये ऐन्द्रं चान्द्रम् इदं सर्वं तैः पठितं, कात्यायनप्रभृतिः उपवर्षेण पाठितं, तत्सर्वं शिवस्य हुङ्कारमात्रेण ते सर्वेपि प्रतिक्षिप्ताः। शिवः हुङ्कारमात्रं करोति। ततः परं कात्यायनः यथावत् पाणिनि सूत्राणाम् अथवा पाणिनिना ज्ञातस्य व्याकरणस्य वार्तिकं रचयति। एवं रूपेण एका पाणिनि कथा अत्र मध्येपि श्रूयते। ततः परं मया गुणाढ्यकथा इदानीं वक्तव्या। गुणाढ्यः इति इतः परम् एवं जातं, कथाः श्रावयित्वा वररुचिः कात्यायनः गच्छति। काणभूतेः निकटे गुणाढ्यः कतिचित् वर्षेभ्यः परं वर्षेभ्यः परं सः आयाति। तदानीं गुणाढ्यस्य वृत्तान्तं पृच्छति काणभूतिः। गुणाढ्यः स्ववृत्तान्तं कथयति। सोमशर्मा इति प्रतिष्ठानपुरं, वस्तुतः तत् पुरं दक्षिणक्षेत्रं, कर्णाटकप्रदेशः इत्येव प्रायेण प्रतिष्ठानपुरम् इति केचन इतिहासविदः वदन्ति। प्रतिष्ठानपुरे सोमशर्मा इति एकः आसीत्। तस्य अपत्यत्रयम्, एकः वत्सः, एकः गुल्मकः, एका कन्या श्रुतार्था इति। श्रुतार्था नागकुमारेण कीर्तिसेन नामकेन सह प्रणयं कृत्वा गुणाढ्यनामकम् अपत्यं प्रसूते। अयं गुणाढ्यः, गुणाढ्यस्य इयं कथा भवति। तत्र गुणाढ्यः सातवाहनस्य राज्ये प्रधानमन्त्रीरूपेण आसीत्। सातवाहनः कथम् इत्युक्ते तत्रापि एका लघुकथा। दीपकर्णी इति एकः राजा, तत्रत्य पुरस्य राजा दीपकर्णी इति, तस्याः भार्या शक्तिमती इति। शक्तिमती दिवं गच्छति। दीपकर्णी वैराग्येण वनं गच्छति, वैराग्यं प्राप्य वनं गच्छति। अराजकं राज्यम् इदं भविष्यति इति खेदेन एकदा शिवः तत् स्वप्नं प्रविश्य वदति, प्रातःकाले सिंहस्य उपरि कश्चित् उपविशति बालः,
दिव्यः बालः स एव भवतः पुत्रः इति। तदानीं सिंहस्य उपरि उपविष्टः एकः बालः तेन दृश्यते। सः अनन्तरं सिंहं यदा पश्यति तदानीं सिंहः सः सातः इति नामकः यक्षः पूर्वमासीत्, तस्यापि शापः विमुक्तः भवति। तस्य तद् वाहनं यस्य, सातः वाहनं यस्य बालस्य, सः सातवाहनः इति प्रसिद्धः। कुत्रचित् तदेव अपभ्रंशं कृत्वा बहुत्र हेमचन्द्राचार्य एतैरपि शालवाहनः, हालवाहनः इति प्राकृतादिषु शालवाहनः, शालिवाहनः इति अयमेव शालिवाहनः इति उच्यते। अयं दिव्यः पुरुषः। अयं जलक्रीडां स्वराज्ञिभिः सह जलक्रीडां करोति कदाचित्, नाम कथां कथयति। कुतः संस्कृते गुणाढ्यस्य द्वेषः इत्यत्र इयं कथा। तदानीम् एका सः मोदकैः सातवाहनः स्त्रियं ताडयन् भवति। तदानीं राज्ञी कथयति, मोदकैस्ताडय, मोदकैः मा उदकैः ताडयति, मोदकैस्ताडयति वदति। परन्तु अयं तु तथा सम्यक् संस्कृतं न जानाति। अयं गत्वा मोदकम् आनयति, मोदकेन ताडयति। तदानीं सन्धिमपि न जानाति भवान् इति तस्याः पत्नी निन्दां करोति, तस्य पत्नी निन्दां करोति। तत् श्रुत्वा अत्यन्तं खिन्नः, मया लक्ष्मी सम्यक् अर्जिता, सरस्वती अर्जनीया इति सातवाहनं गुणाढ्यं पृच्छति, प्रधानमन्त्रिणं गुणाढ्यं पृच्छति। सः वदति, वस्तुतः 12 वर्षाणि अपेक्षितानि व्याकरणस्य अध्ययनार्थम्। अहं 6 वर्षेषु व्याकरणं सम्यक्तया पाठयितुं शक्नोमि। अस्तु 6 वर्षाणि खलु, तर्हि तदानीं शर्ववर्मा इति एकः, सः वदति, किमर्थम् एतावन् कालः, अहं 6 मासेषु व्याकरणं पाठयामि। सः कातन्त्रव्याकरणमिति किञ्चित् ज्ञात्वा सः तत् पाठयति। समाम्नात शब्दसमूहः इति एवं रूपेण सूत्राणि तत्रत्य सूत्राणि सन्ति। तदानीम् अयं गुणाढ्यः अत्यन्तं खिन्नः भवति। यदर्थम् अस्माभिः एतावान् कालः स्वीक्रियते व्याकरणं, सः तन्त्रेण, केनचित् तन्त्रेण, दुष्ट उपायेन 6 मासेषु पाठयति। इतः परमहं संस्कृतं न भाषे, संस्कृतं न शृणोमि इति गुणाढ्यस्य कोपः। अतः गुणाढ्यः अन्यत्र विन्ध्यावनं प्रति प्रविशति। वनं प्रविश्य तत्रत्य काणभूतेः संवादं, भूत्या सह संवादं करोति। तेन गुणाढ्यः स्ववृत्तान्तमपि ज्ञास्यति। ततश्च सः शापात् विमुक्तः भवति इति एवं रूपेण कथाः प्रथमलम्बके, वस्तुतः मया कति लम्बकम् इत्यादि आरम्भे नैव उक्तम्, 18 लम्बकानि सन्ति। तत्र प्रथमकथापीठमिति लम्बकम्। अस्मिन् लम्बके विद्यमानाः प्रायेण प्रधानाः कथाः। तत्र कातन्त्रव्याकरणं कथमुत्पन्नम् इत्यत्रापि एका कथा अस्ति। शर्ववर्मा कार्तिकेयं पूजयति। कार्तिकेयः देवः एव तद्व्याकरणं वदति। तदानीं सः सूचितः कार्तिकेयेन, भवान् इदं व्याकरणं दिव्यपुरुषाय कथयेत्, तदानीं व्याकरणं प्रसिद्धं भविष्यति इति। अद्यापि वङ्गप्रदेशादिषु इदं व्याकरणम् अध्ययनपरम्परायाम् अस्ति इति श्रूयते। इतः पूर्वं तु आसीत् इति श्रूयते। तर्हि एवं रूपेण प्रथमवर्णके, प्रथमलम्बके, लम्बकशब्दः वस्तुतः पैशाचभाषायां वर्तमान लम्भकशब्दस्य अपभ्रंशः। संस्कृतभाषायां लम्बकशब्दस्य कोऽपि अर्थः न वर्तते। लम्बकं, लम्भकं, इति तादृशं किञ्चित् तत् यथा तत्र आसीत्। बृहत्कथायां लम्भकपदम् आसीत्, तदेव पदं स्वीकृत्य तरङ्गपदमपि तथैव स्वीकृत्य अत्र सोमदेवेन प्रथमलम्बकम् एवं रूपेण उक्तं। तस्य संक्षेपरूपेण मया एताः कथाः सङ्गृहीताः। एतावत् उक्त्वा
स्ववाणेः वाण्याः विरामं प्रयच्छामि, उपसंहरामि। धन्यवादाः। अस्मिन् कथासत्रे कथासरित्सागरस्य स्वारवत्तया निरूपणेन अस्मान् सर्वान् रञ्जितवद्भ्यः नचिकेतवर्येभ्यः धन्यवादाः। अधुना सत्राध्यक्षान् महाबलेश्वराचार्यान् प्रार्थयामि यत् अस्य सत्रस्य विषये किञ्चित् उक्त्वा अस्माकं मार्गनिर्देशनं कुर्वन्तु। आचार्य म्यूट् अस्ति। सर्वेभ्यः प्रणामाः। कथाश्रवणं सर्वेषाम् इष्टदायकम्। आबालवृद्धं कथाश्रवणं इष्यते एव। विविध प्रकारक ग्रंथाः वर्तन्ते, तद्वत् कथा प्रधान ग्रंथाः अपि वर्तन्ते। यद्यपि पुराणेषु कथाः वर्तन्ते, परन्तु पुराणं कथायाः निरूपणार्थात् कथाश्रवणार्थमेव न वर्तते। परन्तु कथासरित्सागरः, पंचतन्त्रं, हितोपदेशः कथामाध्यमेन धर्मं बोधयन्ति इति कथायाः विशेषः। कदाचित् प्रायेण मासचतुष्टयात् प्राक् कश्चन ज्येष्ठा मह्यं दूरवाणीम् अकरोत्। तस्य सः ज्येष्ठः IKS इति नाम्ना सर्वत्र बहु प्रचारः वर्तते। वयम् IKS विषये बहु आदरवन्तः अपि स्मः, कार्यारम्भमपि कृतवन्तः। परन्तु अत्रत्य वैशिष्ट्यं किम् इत्यस्माभिः उपस्थापनीयम् इति जिज्ञासा प्रवर्तते, चर्चा चलति इति सः अवोचत्। तत्काले मया अयं विषयः उक्तः। कथा ग्रन्थाः संस्कृत क्षेत्रे विद्यमानाः अनितरसाधारणाः इति। कारणं तु कदाचित् केचन ग्रन्थाः अस्मिन् काले नोपयुज्यन्ते इति भवितुमर्हति, परन्तु कथासाहित्यं तु सर्वदा सार्वकालिकं। तत् कदापि कथा कस्यापि जामिताम् उत्पादयति इति नास्ति। तस्मात् कथाग्रन्थानां पुनरुद्धरणम् अथवा तस्य तदाधारेण नीतीनाम् अथवा विषयाणाम् उपस्थापनम् एतत् अपूर्वं वर्तते। यद्यपि कथासरित्सागरः महान् ग्रन्थः, सागरसदृशः एव, तत्र इदानीं यानि नामानि उक्तानि कथयित्रापि महता प्रयासेन तानि नामानि स्मर्तव्यानि भवन्ति। प्रायेण सप्ताहोत्तरं पुनः तानि नामानि कथयतु इति चेत् सोऽपि पुनः पुस्तकम् उद्घाट्य पश्येदिति स्थितिः स्यात्। तथा तत्र नामानि भवन्ति। तथापि अत्यन्त रोचकशैल्या कथायाः अन्तः कथा पुनः अन्तः कथा इत्येवं रूपेण बहुधा विषयाः निरूपिताः। प्रायेण इदं कान्तासंहितम् इत्येव वक्तुं शक्येत कुत्र एतस्य अन्तर्भावः कर्तव्यः इति। काव्यानां तु कान्तासंहितम् इत्यत्र अन्तर्भावः भवितुमर्हति, अथवा कदाचित् अस्माकं गुरुभिः बहवः अत्र उपस्थिताः, अस्माकं गुरुभिः रामचन्द्राचार्यैः उच्यते सुहृत्संहितम् इति। कदाचित् तैः मातृसंहितं, सुहृत्संहितम् इत्यादि पदानि प्रयुज्यन्ते। यद्यपि ग्रन्थदृष्ट्या तानि न प्रसिद्धानि पदानि, परन्तु एतत् सुहृत्संहितं, संहितं नाम धर्मकथनार्थं यथा प्रभुः धर्मे प्रवर्तयति तद्वद्वेदाः प्रवर्तयन्ति, मित्रं यथा प्रवर्तयति धर्मे तथा स्मृतिग्रन्थाः प्रवर्तयन्ति। यथा भार्या स्वपतिं धर्ममार्गे प्रवर्तयति
प्रेरयति तद्वत् काव्यानि प्रेरयन्ति। तद्वत् कथासाहित्यं कुत्र अन्तर्भावयितुं शक्यते इति चेत् कदाचित् तद्विदः शास्त्रविदः अत्र प्रमाणं सुहृत्सम्मितम् इति नूतनतया यथा मित्रं कथाः परस्परं श्रावयामः इत्यादि। अतः तत्तुल्यम् इदं भवितुमर्हति। विशेषेण टीम् त्रयी एतत् आन्लैन् प्लाट्फार्म् वर्तते। अत्र एतद्द्वारा बहूनि कार्याणि अर्थात् लीलया बहुभ्यः प्रापयितुं शक्यन्ते इत्यतः कार्याणि क्रियमाणानि तत्रत्यैः। रवि आचार्याः, भोजराजाचार्याः, अन्ये च ये च अत्र सक्रियाः ते नित्यं साधुशब्दानाम् अन्वाख्यानं कुर्वन्ति अथवा यत्र अस्माकं प्रमादाः भवन्ति तेषां परिमार्जनार्थं सुलभतया प्रयतन्ते। तद्वत् कथामाध्यमेनापि विषयाणां बोधनार्थम् अयं प्रयासः उत्तमः। भोजराजाचार्यस्तु कथाश्रवणे अत्यन्तं निपुणः। प्रतिदिनं सः पाठने गतवर्षे यदा अत्र छात्रान् पाठयति स्म विशेषेण तस्य कक्षायां छात्राः उत्सुकाः भवन्ति। कारणं तु यदि आन्तं भवन्तः श्रद्धया शृण्वन्ति तर्हि अन्ते एकां कथां श्रावयामि इति सः वदति स्म। नित्यं मम कर्णयोरपि तत् पतति स्म भागशः। अतः छात्राः अपि बहु आनन्देन तस्य कक्षायाम् उपविशन्ति स्म। अतः शास्त्रज्ञाः यदि वयं सरसतया कथाः श्रावयितुं प्रभवेम, एवं विषयान् संगृह्य कथाः श्रावयामः, प्रायेण छात्राणाम् आवर्जनार्थमपि अयम् उपायः समीचीनः भवितुमर्हति इति मे आशयः। अद्य गुरुकुलीय छात्रचरः विद्वान् नचिकेताः अपि अत्यन्तं व्यवस्थितरूपेण कथा माध्यमेनापि कदा यद्यपि सः शास्त्रवाक्यार्थादिषु निष्णातः कदाचित् सा शैली कथाश्रवणे उपयोगाय न भवति। अत्र न्यूनानतिरिक्तकथनमित्यपेक्षया आवर्जकतया विषयोपस्थापनं कर्तव्यं। तथा सः नचिकेताः सम्यक् सिद्धतां कृत्वा सर्वेषां श्रोतॄणां यथा अवगमनं स्यात् तथा सः विषयोपस्थापनं कृतवान्। अतः टीम् त्रयी तस्य सङ्घटकान् रवि आचार्याः, भोजराजाचार्याः अन्यानपि अभिनन्दामि। तथैव अद्यतन विषय उपस्थापनं कथां श्रावितवान् नचिकेताः, विद्वान् नचिकेताः, तस्मै अपि विशेषेण अभिनन्दनम् उक्त्वा श्रोतृभ्यः सर्वेभ्यः अपि धन्यवादान् उक्त्वा मम वचः उपसंहरामि। ओम स्वस्ति। अग्रे सारयितुं शक्नुवन्ति। अस्माकं समेषाम् आचार्याः डाक्टर् महाबलेश्वरभट्टवर्याः अद्य अस्मिन् सत्रे समागत्य मार्गनिर्देशनं कृतवन्तः। तेषां कृते धन्यवादान् समर्पयामि। एवमेव चित्ताकर्षकतया समुद्रसदृशस्यैव कथासरित्सागरस्य अन्ततः कथारत्नानि आदाय अस्माकं पुरतः तेषां प्रकाशनं कृतवद्भ्यः नचिकेतवर्येभ्यः अपि धन्यवादाः। अद्य अत्र अस्य सत्रस्य समाप्तिः भवति। संवादसत्रकुसुमैः भूयादेशा सुभारती वाङ्मयस्य प्रपञ्चेन त्रयीभूयात् सुविस्तरा। सर्वेषां कृते धन्यवादाः। अग्रिमेषु सत्रेषु पुनर्मिलामः। धन्यवादाः।